प्रियः। अनिर्विण्णः सदा मर्षे लोकाधिष्ठानमद्भुतः। सनातनतमः कपिलः कपिलव्ययः। स्वस्ति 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 दक्षिणः। अरौधः कुण्डली चक्रे विक्रमयुधिशासनः। शब्दादिकः शब्दसः शिशिरः शर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिरां।